Hello guys, welcome to Unstoppable Ayurved YouTube channel. अथातो रोगानुत्पादनीय अध्यायं व्याख्यास्यामः। इति स्माहुरात्रेयादयो महर्षयः। वेगान्नद्भारयेद्वात वीण्मुत्रक्षवतृक्षुधाम् निद्राकाशश्रमश्वास झुम्भाश्रुच्छर्दिरेतसाम् अधो वातस्य रोधेन गुल्मोदावर्तरुक्लमाः वातमूत्रशकृत्सङ्गद्रष्ट्यग्निवदरद्गदाः शकृतः पिण्डिको द्वेष्ट प्रतिश्याय शिरोरुजः ऊर्ध्ववायुः परीकर्तो हृदयस्योपरोधनम् मुखेन विप्रवृत्तिश्च पूर्वोक्ताश्चामया स्मृताः अङ्गभङ्गाश्मरीबस्तिमेढ्रवंशाणवेदनाः मूत्रस्य रोधात् पूर्वे च प्रायो रोगः तदौषधम् वर्त्यभ्यङ्गावगाहश्च स्वेदनं बस्तिकर्म च अन्नपानं च विड्भेदि विड्रोधोथेषु यक्ष्मषु मूत्रजेषु तु पाने च प्राग्भक्तं शस्यते घृतम् जीर्णान्तिकं चोत्तमया मात्रया योजनाद्वयम् अवपीडकमेतश्च संहितं धारणात् पुनः उद्गारस्यारुचिः कम्पो विबन्धो हृदयो रसोः आत्मानकासहिद्माश्च हिद्मावतत्र भेषजम् शिरोर्तीन्द्रियदौर्बल्यमन्यस्तम्भार्दितं क्षुतैः तीक्ष्णधूमाञ्जनाघ्राणनावनार्कविलोकनैः प्रवर्तयत्श्रुतिं शक्तां स्नेहस्वेदोच्चशीलये शोषाङ्गसादबार्धीर्यसम्मोहभ्रमरद्गदाः तृष्णाया निग्रहात् तत्र सितः सर्वो विदिर्हितः अङ्गभङ्गारुचिग्लानिकार्ष्यशूलभ्रमक्षुधः तत्र योज्यं लघुस्निग्धमूष्णमल्पं च भोजनम् निद्राया मोहमूर्धाक्षी गौरवालस्य जृम्भिकाः अङ्गमर्दश्च तत्रेष्ट स्वप्नसंवाहनानि च कासस्य रोधात् तद्वृद्धिश्वासा रुचिरदामयाः शोषे हिद्माश्च कार्योऽत्र कासहासुतरां विधिः गुल्मरद्रोगसम्मोहाश्रमश्वाश्वाद्विधारितान् हितं विश्रमणं तत्र वातघ्नश्च क्रियाक्रमः जृम्भायाक्षववद्रोगा सर्वश्चानिलजिद्विधिः पिनसाक्षी शिरोरद्रुम्मन्यस्तम्भारुचिभ्रमाः स गुल्मबाष्पतस्तत्र स्वप्नो मध्यं प्रियः कथाः विसर्पकोठकुष्ठाक्षी कण्डुपाण्ड्वामयज्वराः सकाशश्वासरल्लासव्यङ्गक्ष्वयथवो वमेः गण्डुषधूमनाहाररुक्षं भुक्त्वा तदुद्वमः व्यायामश्रुतिरस्रस्य सस्तं चात्र विरेचनम् सक्षारलवणं तैलमभ्यङ्गार्थं च शस्यते शुक्रार्तस्रवणं गुह्य वेदनाक्षयथुज्वराः रद्व्यथामूत्रसङ्गाङ्गभङ्गवृत्त्यश्मषण्डताः ताम्रचूडसुराशालीबस्त्यभ्यङ्गावगाहनम् बस्तिशुद्धिकरे सिद्धं भजे क्षीरं प्रिया स्त्रियः त्रुट्शूलार्तं त्यजे क्षीणं विड्वमं वेगरोधिनम् रोगा सर्वेऽपि जायन्ते वेगोदीरणधारणैः निर्दिष्टं साधनं तत्र भूयिष्ठं येतु तान् प्रति धारयेत्तु सदा वेगान् हितैषी प्रेत्य चेह च लोभेष्याद्वेषमात्सर्यरागादीनां जितेन्द्रियः यतेत च यथा कालं मलानां शोधनं प्रति
अत्यर्थसञ्जितास्ते हि क्रुद्धास्युर्जीवितश्छिदः दोषा कदाचित् कुप्यन्ति जिता लङ्घनपाचनैः ये तु संशोधने शुद्धा न तेषां पुनरुद्भवः यथा क्रमं यथा योगमत ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि वृष्ययोगांश्च कालविः भेषजक्षपिते पथ्यमाहारे बृहणं क्रमात् शालीषष्टिकगोधूममुद्गमांसघृतादिभिः हृद्यदीपनभेषज्य संयोगादृचिपक्तिदेः साभ्यङ्गोर्द्वर्तनस्नाननिरुहस्नेहबस्तिभिः तथा स लभते शर्म सर्वपावकपाटवम् धीवर्णेन्द्रियवैमल्यं वृषतां दैर्घ्यमायुषः ये भूतविषव्याव्यग्निक्षतभङ्गादिसम्भवाः रागद्वेषभयाद्याश्च तेष्युरागन्तवो गदाः शीतोद्भवं दोषचयं वसन्ते विशोधनं ग्रीष्मजमप्रकाले घनात्ययैवार्षिकमासु सम्यक् प्राप्नोति रोगान् ऋतुजान्न जातु।